निवेशनम् पारिजातस्य सुधर्मार्यः सुरालयः रुक्मिण्या हरणं युद्धे प्रमत्यद्विषतो हरे हरस्य जृम्भणं युद्धे बाणस्य भुजक्रन्दनं प्राज्योतिष शम्बरो द्विविधः पीठो मुरपञ्चजनादया माहात्म्यं जवधस्तेषां वाराणस्याश्च दाहनं भारावतरणं भूमेर्निमित्तीकृत्य पाण्डवान् विप्रशापापदेशेन संहारस्वकुलस्य च उद्धवस्य च संवादो वासुदेवस्य चाद्भुता यत्र आत्मविद्या ह्यखिला प्रोक्ता धर्मविनिर्णया ततो मर्त्यपरित्यागात्मयोगानुभावदा युगलक्षणवृत्तिश्च कलौ नृणाम् उपप्लव चतुर्विधश्च प्रलय उत्पत्तिस्त्रिविधा तथा देहत्यागस्य राजर्षैर्विष्णुरादस्य धीमता शाखाप्रणयनं ऋषैर्मार्कण्डे